न्याय शास्त्र के विशेषज्ञ के रूप में बताया। अब तो सेक्रेटरी साहब को पास गए थे जी, ये बात हुई। वो उन्होंने पहले है आज विश्वविद्यालय जाना पड़ेगा, तो मैं आज नहीं आ पाऊंगा इधर, मैं बाद में दूसरे दिन आऊँगा। जी शिक्षा मंत्रिणः श्री कपन चक्रवर्ती महाभागाः एवमेव श्री जगन्नाथ मंदिरस्य स्वामी श्री भक्तिकमल वैष्णव महाराज महाभागाः एवमेव अस्माकं प्राचार्याश्च समागताः सन्ति। तेभ्यः अहं स्वागतं व्याहरामि। सर्वे कृपया उपविष्टमागताः सन्ति। मंदिरस्य स्वामी श्री भक्तिकमल वैष्णव महाराज महाभागाः एवमेव अस्माकं प्राचार्याश्च समागताः सन्ति। तेभ्यः अहं स्वागतं व्याहरामि। सर्वे कृपया उपविशन्तु। एवमेव कार्यक्रमस्यास्य सम्मानित अतिथयः आचार्याः वशिष्ठ त्रिपाठी महाभागाः अपि समागताः सन्ति। सर्वे च प्रार्थ्यन्ते यत् स्वस्थानम् अलङ्कुर्वन्तु इति। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहर विरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। सर्वेषां प्रणामं वन्दनं च उक्त्वा अस्य कार्यक्रमस्य मुख्य अभ्यागताः त्रिपुरा सर्वकारस्य श्री शिक्षामन्त्रिणः श्री तपन चक्रवर्ती महाभागाः एवमेव श्री जगन्नाथ मंदिरस्य स्वामी श्री भक्तकमल वैष्णव महाराजाः एवमेव अस्माकं अस्य कार्यक्रमस्य सम्मानितातिथयः आचार्याः वशिष्ठ त्रिपाठी महाभागाः सर्वे च प्रार्थ्यन्ते यत् स्वस्थानम् अलङ्कुर्वन्तु इति। इदानीं समाप्तिकामो मङ्गलमाचरेत् इति उक्तप्रकारेण कार्यक्रमस्यास्य निर्विघ्नता परिसमाप्तये वैदिकं मङ्गलम् आचरितुम् अहम् आह्वयामि नागपति हेगड़े, मंजुनाथ भट्ट, अरुण भट्ट गणम्। ओम श्री गुरुभ्यो नमः। हरेः ओम। यश्छन्दसां ऋषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव समे
इन्द्रमेधया स्पृणोतु अमृतस्य देवधारणो भूयासम् शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवम् ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय आवहन्ति वितन्वाना कुर्वाणा चिरमात्मनः वासागुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह लोमशां पशुभिः सह हरिः ओम्। वेदघोष पुरस्सरं कार्यक्रमस्यास्य शुभारम्भं कल्पितवतेभ्यः राष्ट्रीय संस्कृत संस्थानस्य राजीव गांधी परिसरस्य नागपति मंजुनाथ अरुणेभ्यः साधुवादाः। इदानीं लौकिकं मङ्गलम् आचरितुम् आहूयते कुमारी रञ्जिता कर। वन्दे देवमुमापतिं सुरगुरुम् वन्दे जगत्कारणम् वन्दे पन्नगभूषणं मृगधरम् वन्दे पशूनां पतिम् वन्दे सूर्यशशाङ्कवह्निनयनम् वन्दे मुकुन्दप्रियम् वन्दे भक्तजनाश्रयं च वरदम् वन्दे शिवं शङ्करम् वन्दे शिवं शङ्करम्। कुमारी रञ्जितायै साधुवादाः। इदानीं राष्ट्रीय संस्कृत संस्थानेन मानित विश्वविद्यालयेन आयोजितस्य शास्त्रार्थ प्रशिक्षणवर्गस्य 17 दिनात्मकस्य अस्य वर्गस्य समुद्घाटनं दीपप्रज्वालन पुरस्सरं कर्तुं सर्वे च गण्याः सप्राचार्याः प्रार्थ्यन्ते यत् दीपप्रज्वालन पुरस्सरं कार्यक्रमस्यास्य समुद्घाटनं कुर्वन्तु इति। एवमेव मातुः अम्बायाः अर्चन पुरस्सरं कार्यक्रमस्यास्य शास्त्रार्थ प्रशिक्षणवर्गस्य च उद्घाटनं कुर्वन्तु इति सर्वे गण्याः स्वामिपादाश्च प्रार्थ्यन्ते। या कुन्देन्दुतोषा
दीपप्रज्वालनपुरस्सरम् अपि च मातुः वन्दनपुरस्सरं च कार्यक्रमस्य अस्य समुद्घाटनं कृतवद्भ्यः सर्वेभ्यः धन्यवादाः। प्रीतः प्रीति प्रमुखवचनं स्वागतं व्याजहार इति कालिदासेन उक्तप्रकारेण समागतानाम् अतिथीनां पाद्य अर्घ्य मधुपर्केण च तेषाम् अर्चनं विधाय तेभ्यः स्वागतं क्रियते। अस्माकम् इयञ्च अस्माकं संस्कृतिर्वर्तते। तदनुसारम् इदानीम् आगतानां सर्वेषामपि अभ्यागतानां सम्माननं कर्तुम् अहं परिसरप्राचार्यान् आचार्यान् सर्वनारायण झा महाभागान् प्रार्थयामि। प्रथमम् अस्य कार्यक्रमस्यास्य अध्यक्षाः स्वामी श्री भक्तिकमल वैष्णव महाराजानां जगन्नाथमन्दिरस्य मुख्यानां सम्माननं कुर्वन्तु इति। पुष्पगुच्छप्रदानेन नारिकेलप्रदानेन एवमेव स्मरणिकाप्रदानेन च तेभ्यः स्वागतं सुस्वागतं कुर्वन्तः सन्ति अस्माकं प्राचार्याः। तेभ्यः भूयांसि नमांसि। एवमेव अस्माकम् अद्यतनस्य विशिष्ट मुख्य अतिथयः त्रिपुरा सर्वकारस्य शिक्षामन्त्रिणः श्री तपनचक्रवर्ती महाभागाः। एतेभ्यः अपि स्मरणिकाप्रदानेन एवं वस्त्रप्रदानेन मालाप्रदानेन च स्वागतं कुर्वन्ति अस्माकं प्राचार्याः। परिसरस्य पक्षतः संस्थानस्य च पक्षतः एतेभ्यः स्वागतं सुस्वागतम्। एवमेव अस्य कार्यक्रमस्य सम्मानितातिथयः आचार्याः वशिष्ठ त्रिपाठी महाभागाः, सम्पूर्णानंद संस्कृत विश्वविद्यालयस्य न्यायशास्त्र विभागाध्यक्षचराः आचार्याः वशिष्ठ त्रिपाठी महाभागाः। एतेभ्यः अपि वस्त्रदानेन स्मरणिकादानेन च पुष्पगुच्छ प्रदानेन च स्वागतं व्याहरन्ति अस्माकं प्राचार्याः। एतेभ्यः सर्वेभ्यः अपि स्वागतं सुस्वागतम्। एवमेव अस्माकं परिसरस्य प्राचार्याः आचार्याः सर्वनारायण झा महाभागाः। एतेभ्यः स्वागतं व्याहर्तुम् अहं प्रार्थनां करोमि। अस्य परिसरस्य धर्मशास्त्र विभागाध्यक्षान् आचार्यान् ललित कुमार साहू महाभागान्। परिसरस्यास्य अध्यक्षाः शास्त्रार्थ प्रशिक्षण वर्गस्य समन्वयकाः। एतेभ्यः स्वागतं व्याहरन्तु इति आचार्यान् ललित कुमार साहू महाभागान् अहं प्रार्थयामि। 17 दिनात्मकस्य अस्य वर्गस्य सम्पूर्णम् उत्तरदायित्वम् आवहन्ति एते प्राचार्याः। एते समादिष्टाः सर्वे वयं कार्यक्रमेऽस्मिन् समुपस्थिताः सन्ति। भूयो भूयः धन्यवादाः। इदानीं सर्वेषाम् अतिथीनां विदुषां प्रतिभागिनां छात्राणां कृते स्वागतं वाचिकरूपेण व्याहर्तुम् अहं प्रार्थयामि परिसरस्यास्य प्राचार्यान् आचार्यान् सर्वनारायण झा महाभागान्। या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवी विश्वम्। अद्य अस्यां सभायां अस्माकं संरक्षकाः
जगन्नाथ मंदिरस्य स्वामिपादाः विराजन्ते। मान्याः अध्यक्षाः अद्य आध्यक्षं निर्वहन्ति। त्रिपुरा सर्वकारस्य तपस्विनः तपसः मूर्तिभूताः विद्वांसः सहृदयाः अस्माकं कृते यथा केंद्रे मंत्रिणः अस्माकं मानव संसाधन विकास मंत्रिणः भवन्ति तथैव अत्र अस्मिन् सर्वकारे अस्माकं प्रतिनिधिभूताः मंत्रिणः तपन चक्रवर्ती महोदयाः मुख्यातिथ्यम् अद्य निर्वहन्ति। शास्त्रार्थस्य यदा नाम श्रूयते तदा झटित्येव मनसि वाराणस्याः स्थानमागच्छति। किंच जगद्गुरु शंकराचार्यस्य श्रृंगेरी पीठ शारदापीठस्य स्वामिनः स्मृतिः साक्षात् आयाति। स्वामीपादानाम् उपस्थितिः अत्र तु नास्ति, किन्तु वाराणस्याः प्रतिनिधिभूताः न्यायशास्त्रस्य निष्णाताः अन्येषु शास्त्रेष्वपि कृतभूरिपरिश्रमाः अस्माकं गुरवः प्रातस्मरणीयाः श्री वशिष्ठ त्रिपाठी महाशयाः विराजन्ते। एषा सभा अभूतपूर्वा अस्ति इति प्रतिभाति। न केवलम् अहं वच्मि, संपूर्णे भारते यत्र क्वापि एषा सूचना गता तत्र सर्वैः स्वभावतया इदमेव उक्तं तत् एतादृशः कार्यक्रमः तु न श्रूयते स्म। प्रथमवारमेव एतादृशः कार्यक्रमः राष्ट्रीयसंस्कृतसंस्थानेन अनुष्ठीयते। अस्माकं कृते महतः सौभाग्यस्य विषयः। एतस्यां सभायाम् अध्यक्षवर्याणां स्वामिपादानां भवतां पक्षतः राष्ट्रीय संस्कृत संस्थानस्य कुलपति महोदयानां पक्षतः अस्य परिसर पक्षतः अहं हृदयेन वारं वारं स्वागतं व्याहरामि आचार्याणाम् अध्यक्षपादानाम्। अस्माकं केंद्र सर्वकारस्य मंत्रिणः अद्य न भवतु नाम, किंतु अस्माकं ये स्थानीयाः मानव संसाधन विकास मंत्रिणः सन्ति ते केंद्र सर्वकारस्यापि प्रतिनिधिभूताः अस्माकं मध्ये विराजमानाः सन्ति। ते तु दूरे भवन्ति, किंतु अस्माकम् उपस्थिताः ये मंत्रिणः तपसः मूर्तयः सन्ति, तपन चक्रवर्ती महाभागाः ते वस्तुतः तपसः मूर्तयः सन्ति। तेषां महान् तपः वर्तते। एतेषां कृपा प्रभावात् एव भवन्तः जानन्ति न वा जानन्ति यस्मिन् भवने वयं निवसामः तद् भवनं श्रीमद्भिः तपन चक्रवर्ती महोदयैरेव दत्तं वर्तते। भवन्तः जानन्ति बहुत्र परिसरस्य आरंभः भवति, किंतु भूमिः न तिष्ठति। तत्र भूमेः प्राप्त्यर्थं भूमिं प्राप्त्यर्थं महान् श्रमः अस्माभिः क्रियते। राज्य सर्वकारः न शृणोति प्रायः, किंतु अत्रत्यः सर्वकारः आनंदपूर्वकं प्रसन्नचित्तेन भूमेः आरंभे एव व्यवस्था कृता। तत्र तपन चक्रवर्ती महोदयानां किंच अत्र ये मुख्यमंत्रिणः सन्ति अस्माकं तेषां कृपा प्रसादात् प्रशस्ता भूमिः अस्माभिः प्राप्ता। तत्र निर्माण कार्यमपि इदानीं प्रचलन् अस्ति इति भवन्तः जानन्तु।
अत्र अस्माकं ये मुख्यमन्त्रिणः सन्ति ते अस्माकं पार्श्वे निवसन्ति, अस्माकं शिक्षामन्त्रिणः अस्माकं पार्श्वे निवसन्ति। सर्वदैव एतेषां मनसि एषा धारणा तिष्ठति यत् इदं संस्थानं राष्ट्रीय संस्कृत संस्थानं न केवलं केन्द्र सर्वकारस्य अपितु राज्य सर्वकारस्यापि वर्तते। राज्य सर्वकारस्य यद् दायित्वं तद् दायित्वं निर्वोढुं तपनचक्रवर्ती महोदयाः किञ्च अस्माकं मुख्यमन्त्रिणः सर्वदैव प्रयत्नरताः सन्तीति ह्यः मया दृष्टं। यतोहि ह्यः अहं तत्र गतवान् आसम्। यथा अस्माकं मानव संसाधन विकास मन्त्रालयस्य मन्त्रिणः मान्याः स्मृति जुबिनी ईरानी महाशयाः संस्थानस्य विषये सर्वमपि पृच्छन्ति। संस्थानं कथं प्रचलति, किमपि सौविध्यम् असौविध्यम् अस्ति वा, धनस्य अभावस्तु नास्ति वा, एते ताः सर्वदैव पृच्छन्ति कुलपति महोदयं। तथैव यदा अहं तत्र भवतां पार्श्वे ह्यः सचिवालयं गतवान् तदानीम् एते सम्यक्तया सर्वमपि वृत्तं पृष्टवन्तः। किमपि असौविध्यं तु नास्ति, साहाय्यम् अपेक्षते वा, कष्टं तु नास्ति, स्थानम् अस्ति न वा, कथं प्रचलति अध्यापनं, कथं शोधः, किं कर्तुं शक्यते, कथं विकासः भवेत् संस्थानस्य, एतत् सर्वमपि वृत्तम्। एते अतिथिरूपेण नैव अत्र समागताः केवलं। ह्यः एतैः साकं वार्तां विधाय अहम् अनुभूतवान् यत् एतेषां महती प्रीतिः अस्ति अस्माकं संस्थाने। एते संस्थानस्य अभ्युन्नतिं वाञ्छन्ति। अभ्युन्नत्यर्थं किं कर्तुं शक्यते, कथं साहाय्यं कर्तुं शक्यते, झटित्येव शिक्षा सचिवस्य कृते मां प्रेषितवन्तः कि एकवारं शिक्षा सचिवं मिलन्तु, मिलित्वा वदन्तु किमपि काठिन्यं चेत् ते अपाकरिष्यन्ति, ते साहाय्यम् आचरिष्यन्ति। तो एतादृशी धारणा, एतादृशी भावना तपन चक्रवर्ती महोदयानां वर्तते अस्मान् प्रति। एतेषां सहयोगेन, एतेषां कृपया, एतेषां श्री तपन चक्रवर्ती महोदयानाम् आशीर्वचोभिः नूनमेव इदं पीठं प्रतिदिनम् अग्रेसरं भवेत् इति प्रतिभाति। शास्त्रदृष्ट्या, शास्त्रार्थदृष्ट्या च यदा शास्त्रार्थ इति पदम् आयाति तदा साक्षादेव वशिष्ठ त्रिपाठी महोदयानां मूर्तिः पुरतः समायाति। शास्त्रार्थे निष्णाताः, शास्त्रार्थ परंपरायां यद् गांभीर्यमस्ति श्रीमतां वशिष्ठ त्रिपाठी महाभागानां, तस्मिन् विषये किमपि वक्तुं न शक्यते। न केवलं काश्यां, संपूर्णे विश्वे न्यायशास्त्रे एतेषां या दक्षता अस्ति, या प्रसिद्धिः वर्तते। इदानीमपि भवन्तः अस्माकं मन्त्रिमहोदयाः जानन्ति न वा, इदानीमपि प्रातरारभ्य रात्रिं यावत् छात्रान् पाठयन्ति। सेवानिवृत्ताः सन्तोपि छात्रान् प्रतिदिनं पाठयन्ति, अहर्निशं पाठयन्ति। धनं स्वीकृत्य अपि पाठयितुं नेच्छन्ति अद्यत्वे जनाः विद्वांसः। किन्तु श्रीमन्तः त्रिपाठी महाशयाः सेवानिवृत्तेः अनन्तरमपि आदिनं छात्रान् पाठयन्तः भवन्ति इति अस्माकं कृते प्रमोदस्य विषयः, सन्तोषस्यायम् अवसरः। अस्माकं चक्रवर्ती महोदयाः प्रायः न जानन्ति, अत्र अस्यां सभायां भारतस्य विभिन्नेभ्यः प्रदेशेभ्यः तस्य शास्त्रस्य ये निष्णाताः विद्वांसः सन्ति, यथा मीमांसायां कर्णाटक प्रदेशात् समागताः सन्ति अस्माकं मीमांसा मर्मज्ञाः आचार्याः सुब्राय भट्ट महोदयाः। मीमांसा शास्त्रं पाठयितुं छात्राणां प्रशिक्षणं दातुम् आदरणीयाः सुब्राय भट्ट महोदयाः सन्ति। ते आगताः सन्ति कर्णाटकतः छात्रान् प्रशिक्षणं दातुं मीमांसायां। किञ्च साहित्यशास्त्रे व्याकरणे च येषां महती प्रसिद्धिः अस्ति, महान्तः विद्वांसः सन्ति।
आचार्याः रामकुमार शर्माणः जयपुरतः समागताः सन्ति। अस्माकं परिसरे आचार्याः सन्ति। शास्त्राणां तथा अध्ययनं एभिः कृतं वर्तते यस्मिन् विषये किमपि वक्तुं तथा न शक्यते। इति रामकुमार शर्माणः राजस्थानतः समागताः सन्ति शास्त्रार्थ प्रशिक्षणं दातुम्। उत्कलप्रदेशस्य शिरोमणिः वैयाकरणाः आचार्याः हरेकृष्ण महापात्र महोदयाः अत्र विराजन्ते व्याकरणशिक्षणं प्रदातुं व्याकरणस्य छात्राणां प्रशिक्षणं दातुं। किञ्च कर्णाटकप्रदेशस्यैव अद्वैतवेदान्तस्य महान्तः विद्वांसः श्री गणेश ईश्वर भट्ट महोदयाः ते वेदान्तस्य प्रशिक्षणं दातुम् अत्र अस्माकं पुरतः विराजमानाः वर्तन्ते। अन्ये च विद्वांसः आगन्तारः सन्ति। इदानीं केचन मध्याह्ने आगमिष्यन्ति, केचन रात्रौ आगमिष्यन्ति। प्रतिदिनं नूतनाः विद्वांसः आगमिष्यन्ति शास्त्रार्थस्य प्रदर्शनं कर्तुम्। इति धिया भवतां सर्वेषां पक्षतः विशेषतः एषा शिक्षण संस्था अस्ति। शिक्षण संस्थायाः आध्यक्षं निर्वहन्ति अस्माकं तपन चक्रवर्ती महोदयाः। तपन चक्रवर्ती महोदयानां पक्षतः श्रीमतां सर्वेषामपि विदुषाम् अहं पौनः पुण्येन हार्दं स्वागतं व्याहरामि। अस्माकम् अयं परिसरः पूर्वोत्तर राज्ये अस्ति। पूर्वोत्तर राज्ये संस्कृतस्य प्रचारः प्रसारः कथं भवेत् इति धिया अस्माकं ये संकायाध्यक्षाः सन्ति, संकायप्रमुखाः, संकायाः आचार्याः, सहाचार्याः, आचार्याः ते सर्वेपि सर्वदैव सन्नद्धाः भवन्ति। अस्मिन् कार्यक्रमेपि तेषां भूमिका महती अस्ति। तेषां सत्प्रयासेनैव एषः कार्यक्रमः अस्माभिः प्रचाल्यते। तत्र अग्रगण्याः सन्ति अस्माकं ये वरिष्ठाः आचार्याः प्रोफेसर ललित कुमार साहू महोदयाः अस्माकं पुरतः विराजमानाः सन्ति। साहित्य विभागाध्यक्षाः प्रोफेसर सच्चिदानंद तिवारी महोदयाः अस्माकं पुरतः विद्यमानाः सन्ति। व्याकरणशास्त्रे मूर्धन्याः विद्वांसः आचार्याः धनीन्द्र कुमार झा महोदयाः अस्माकं पुरतः विद्यमानाः सन्ति। अन्ये च बहवः अत्र परिसरीयाः विद्वांसः छात्राः समुपस्थिताः वर्तन्ते। तेषां सर्वेषामपि समासेन अहं स्वागतं व्याहरामि। वस्तुतः अद्य अस्मदीय कुलपति महोदयानाम् आगमनम् इतः पूर्वं निर्धारितम् आसीत्। ते यदा श्रुतवन्तः यदा अस्माकं शिक्षा मंत्रिणः तपन चक्रवर्ती महाशयाः आगमिष्यन्ति तस्मिन् दिने ते उक्तवन्तः नूनमेव अहम् आगमिष्यामि, किन्तु तेषां किमपि तथा अत्यावश्यकं कार्यं जातं तद्वशात् ते न आगतवन्तः। तेषाम् इयं संकल्पना आचार्याणाम् अस्माकं कुलपतिवर्याणां प्रोफेसर परमेश्वर नारायण शास्त्री महोदयानाम् एषा या संकल्पना अस्ति तस्यां संकल्पनायां ते स्वयं अद्य उपस्थिताः न सन्ति, तथापि ते यत्र क्वापि सन्ति तेषाम् अस्यां सभायां वयं स्वागतं कुर्मः छात्रपक्षतः परिसरपक्षतश्च। अस्मिन् कर्मणि अस्माकं छात्राः संलग्नाः सन्ति, बहवः स्वयंसेवकाः सन्ति, कार्यकर्तारः सन्ति। ते नूनमेव अस्माकं कृते धन्यवादार्हाः स्वागतार्हाः सन्ति। तेषां सर्वेषां वर्धापनम् अभिनन्दनं स्वागतं च करोमि। विशेषतः ते छात्राः स्वागतार्हाः ये विभिन्नेभ्यः प्रदेशेभ्यः कष्टं सोढ्वा अत्र आगतवन्तः सन्ति। मार्गे महत् कष्टं जातमिति अहम् अनुभवामि। अनुभवः अस्ति कि मार्गे तु कष्टं भवत्येव, तथापि कष्टं सोढ्वा भवन्तः अत्र आगतवन्तः सन्ति इति अस्माकं कृते साहाय्यमस्ति, साहाय्यम् आचरितवन्तः सन्ति। अस्यां सभायां विशेषतः तेषां ये प्रशिक्षणार्थिनः सन्ति तेषां स्वागतं हृदयेन पुनः पुनः वर्धापनं वर्तते। अस्याः सभायाः साफल्यम् अत्रत्यैः नागरिकैः भवितुमर्हति। अत्रत्याः ये नागरिकाः समायाताः वर्तन्ते तेषां विशिष्टानां नागरिकानां
भवतां सर्वेषां पक्षतः स्वागतम्। बहवः जनाः मीडिया पक्षतः समायान्ति समाचारं स्वीकर्तुं समाचारं प्रकाशयितुं, तेषां सर्वेषामपि अत्र पुनः पुण्येन स्वागतम्। शास्त्रार्थस्य उद्देश्यं किमस्ति इति अस्माकं ये इतः अनन्तरं वरिष्ठाः ललितकुमारसाहु महोदयाः प्रवक्ष्यन्ति, किन्तु अस्माकम् उद्देश्यं किं तत्र च अत्रैव पूर्वोत्तरराज्ये अगरतलायामेव एषः कार्यक्रमः कथं भवतु इति अस्मिन् अस्ति अस्माकं मन्त्रालयस्य, अस्माकं मन्त्रिमहोदयानाम्, अस्माकं कुलपतिमहोदयानां काचित् भावना, कश्चन सङ्कल्पः अस्ति। मन्त्रालये एकस्मिन् दिने वार्तायाः क्रमे अयं विषयः आगतः कि पूर्वोत्तरराज्ये संस्कृतस्य कथं प्रचारः प्रसारः स्यात्, पूर्वोत्तरस्य कृते विशेषतया अस्माभिः किं कर्तुं शक्यते, तत्रत्यानां छात्राणाम् अभिरुचिः शास्त्रे कथं स्यात्। तर्हि मन्त्रालयस्य अधिकारिभिः अस्माकं कुलपतिमहोदयैः अहं च विचार्य चिन्तनं कृतवान् कि किमपि वस्तु दृष्ट्वा तत्र स्नेहः उत्पद्यते, किमपि सुन्दरं वस्तु दृश्यते चेत् वारं वारं तत्र अटैचमेंट भवति, दर्शनेन अटैचमेंट भवति, श्रवणेन अटैचमेंट भवति। तो अत्रत्याः ये छात्राः ते यदि शास्त्रार्थ परंपरां शृणुयुः किंच पश्येयुः तर्हि तेषाम् आकर्षणं तत्र स्यात्। यतोहि प्रथमं किं भवति, अटैचमेंट भवति। यावत् कालम् अटैचमेंट न भवति तावत् कालं तत्र प्रवृत्तिः न भवति। तो छात्राणां प्रवृत्तिः कथं स्यात्, तो छात्राः पश्येयुः, तादृशं कार्यक्रमं पश्येयुः, तादृशीं प्रतिष्ठां छात्राः पश्येयुः। प्रतिष्ठां कथं पश्येयुः, पूर्वोत्तरराज्यस्य छात्राः दिल्लीं प्रति आगत्य तु शास्त्रार्थसभां द्रष्टुं न शक्नुवन्ति, वरं यद पूर्वोत्तरराज्ये अगरतलायां यदि स्वकीये परिसरे एतादृशः कार्यक्रमः भवेत् तर्हि पूर्वोत्तरस्य केचन छात्राः तत्र उपविश्य न्यूनतमं पश्येयुः। दर्शनेन तेषां चेतसि एषा भावना आगच्छेत् यत् अस्माभिरपि एवं कर्तुं शक्यते, अहमपि तत्र शास्त्रार्थसभायां गमिष्यामि, अहमपि तादृशः विद्वान् भविष्यामि, अस्मदीया अपि तावती प्रतिष्ठा भविष्यति। एषा स्पृहा यावत् कालं न भवति तावत् कालं प्रीतिः शास्त्रे न भवति, शास्त्रे प्रवृत्तिः न भवति इति धिया पूर्वोत्तरे तत्रापि अगरतलायामेव कथं गुवाहाटी नगरे अपि कर्तुं शक्यते स्म इति पूर्वम् अस्मदीया संकल्पना आसीत्, किन्तु अत्रत्याः मुख्यमन्त्रिणः अत्रत्याः शिक्षामन्त्रिणः सहृदयाः सन्ति, संस्कृतं प्रति एतेषाम् अनुरागः वर्तते, एते साहाय्यम् आचरन्ति सर्वदैव। अस्माकं प्रथमं कर्तव्यं यत् एतेषां समादरः अस्माभिः करणीयः अस्य प्रदेशस्य मन्त्रिणः च। ह्यः मन्त्रिमहोदयाः अस्माभिः निवेदिताः, छात्राणां चयनम् अस्माभिः कृतं। तत्र पूर्वोत्तरस्य छात्राः न सन्ति, न चिताः पूर्वोत्तरस्य छात्राः। मनसि दुःखमासीत्, इदानीमपि अस्ति। अस्माकम् अत्र परिसरः वर्तते, संपूर्णेपि पूर्वोत्तरे बहवः छात्राः संस्कृतं पठन्तः सन्ति। तेषां चयनम् अस्य कार्यक्रमस्य कृते न जातं। वस्तुतः एषः कार्यक्रमः शास्त्रार्थस्य वर्तते। शास्त्रे येषां गाम्भीर्यमस्ति तेषामेव चयनम् अस्माभिः कृतं। ये छात्राः न चिताः बहिः सन्ति, अत्रापि आगन्तुं न शक्नुवन्ति, तेषामपि लाभः कथं भवेत् इति धिया सम्पूर्णस्यापि कार्यक्रमस्य प्रशिक्षणस्य किञ्च शास्त्रार्थ प्रदर्शनस्य वीडियोग्राफी कारयित्वा सम्पूर्णे विश्वे गच्छतु, सम्पूर्णस्य
संपूर्णस्य विश्वस्य छात्राः विद्वांसश्च इमं कार्यक्रमं पश्येयुः, शास्त्रार्थ परंपरां पश्येयुः, शास्त्रार्थः कथं क्रियते इति शृणुयुः इति एषा या संकल्पना, तया संकल्पना एव अत्र अस्मिन् परिसरे अयं कार्यक्रमः अस्माभिः आयोजितः। ये छात्राः पूर्वोत्तर राज्यस्य न चिताः अस्माकं परिसरे पठन्तः सन्ति, तेषां कृतेपि विशेषतया अनुमतिः वर्तते। यद्यपि ते न चिताः तथापि तेषु ये केचन छात्राः तादृशाः सन्ति पूर्वोत्तरस्य, ये शास्त्रार्थ सभायां तत्र गत्वा श्रोतुम् इच्छन्ति, भागं च ग्रहीतुम् इच्छन्ति, तेषां कृते अनुमतिः वर्तते। ते तत्र गत्वा श्रोतुं शक्नुवन्ति, भागं च ग्रहीतुं शक्नुवन्ति। ह्यः अहं निवेदितवान् मन्त्री महोदयं यद् एषः कार्यक्रमः कीदृशः वर्तते। मार्निंग 5:30 तः आरभ्य रात्रि 10 वादनं यावत् 5:30 AM to 10 PM एषः प्रशिक्षण कार्यक्रमः वर्तते। एतादृशः प्रशिक्षण कार्यक्रमः कुत्रापि न श्रूयते। अद्भुतोऽयं कार्यक्रमः, यस्य आरम्भः दीपप्रज्वालनं प्रातः 5:30 वादने भविष्यति, पुनः दीपनिर्वापनं रात्रौ 10 वादने भविष्यति। प्रातः 5:30 तः आरभ्य रात्रि 10 वादनं यावत् एते ये प्रशिक्षार्थिनः आगताः विद्वांसः सन्ति, ते किञ्च अस्माकं ये प्रशिक्षकाः सन्ति महान्तः विद्वांसः समागताः, ते सर्वेपि तत्र प्रातरारभ्य 10 वादन रात्रिं यावत् तत्रैव संलग्नाः भविष्यन्ति इति महतः प्रमोदस्य विषयः, आश्चर्यजनकश्च विषयः। एतादृशः कार्यक्रमः कुत्रापि अस्माभिः न श्रूयते स्म। अहं तु वारं वारं स्मरामि मंत्री महोदयस्य भावनां। ह्यः सम्यक्तया स्पष्टतया यथा चिरपरिचितः आसीत् इति धिया संस्थानस्य विषये किं प्रचलति, किं कष्टं वर्तते, कथं भवनस्य निर्माणं भवेत् इत्यादि विषयान् एते पृष्टवन्तः। किञ्च उक्तवन्तः यत्किमपि साहाय्यं भविष्यति अहं करिष्यामि। एतादृशः सहृदयः मन्त्री अस्माकं पुरतः सन्ति। एकवारं भवतां सर्वेषां पक्षतः हार्दिकं स्वागतम्, अभिनन्दनं, वर्धापनं च वर्तते तपन चक्रवर्ती महोदयानाम्। एषः कार्यक्रमः आचार्याणां ऋषीणाम् आशीर्वचोभिरेव सम्पूर्णतां यास्यति। तत्र संरक्षकाः, आशीर्वचनकर्तारः, तपोमूर्तयः, अस्माकं स्वामीपादाः अस्माकं मध्ये विराजमानाः वर्तन्ते। तेषाम् आशीर्वचोभिः नूनमेव एषः कार्यक्रमः साफल्यमधिगच्छेत् इति विश्वसिमि। तेषाम् आशीर्वचनं वर्तते। अस्माकं यत्किमपि प्रयोजनं भवति वयं तत्र गच्छामः, तेषां चरणकमलयोः प्रणितिततिं समर्प्य ये स्वामी महोदयाः अस्माकम् इदं प्रयोजनं वर्तते, साहाय्यम् आचरन्तु, सर्वदैव तेषां वरदहस्ताः भवामः इत्येतदर्थम् अध्यक्षाणां स्वामीपादानां पुनः एकवारं स्वागतम्। अस्माकं वसिष्ठ त्रिपाठीवर्याः ते न्यायमूर्तयः, न्यायशास्त्र विशेषज्ञाः, वयोवृद्धाः, ज्ञानवृद्धाः, महान्तः शास्त्रार्थिनः। तेषां कृपा प्रसादात् अस्माकम् अयं शैक्षिक कार्यक्रमः पूर्णतां नूनं गच्छेत्। तेषां सकाशात् प्रतिदिनम् आशीर्वचनं स्वीकरिष्यामः, सभायाम् उपविश्य प्रशिक्षणं प्राप्स्यामः इति धिया तेषां कृते तु स्वागतं किं, वर्धापनं किम्, अभिनन्दनं किं, प्रणतिततिं समर्प्य अहं विरमामि। अतिथीनां परिचय पुरस्सरं सर्वानपि स्वागते कृतवन्तः, स्वागतं व्याहृतवन्तः सर्वेभ्यः आचार्येभ्यः सर्वनारायण झा महोदयेभ्यः। अतः तेभ्योऽपि
कार्यक्रमेऽस्मिन् परिसरपक्षतः सर्वेषां पक्षतः अहं पौनः पुन्येन स्वागतं व्याहरामि। इदानीं स्वागतगीतेन साकं सर्वानपि स्वागते कर्तुं समागच्छन्ति अस्माकं परिसरस्य छात्राः। अतः तान् अहम् आह्वयामि स्वागतगीतं गातुम्। भवद्भिर्विहिता तथा धन्या सभेयं मोदते। भवद्भिर्विहिता तथा धन्या सभेयं मोदते। उपकृता कुरुते सदा
कुरुते सतां भवतां हि गुणगणकीर्तनम् प्रणतिभावे व्याहराम स्वागतं शुभवन्दनम् प्रणतिभावे व्याहराम स्वागतं शुभवन्दनम् स्वागतं शुभवन्दनम् स्वागतं शुभवन्दनम् स्वागतं शुभवन्दनम्। धन्यवाद। अत्यंत सुश्राव्येण रूपेण मधुरेण स्वरेण च स्वागतगीतं गीतवतेभ्यः सर्वेभ्यः छात्रेभ्यः धन्यवादाः। इदानीं कार्यक्रमस्यास्य उद्देश्यं स्वरूपं च उक्त्वा प्रास्ताविकवचांसि वक्तुं प्रार्थ्यन्ते धर्मशास्त्रविभागाध्यक्षाः आचार्याः ललितकुमार साहू महाभागाः। वागीसद्यः सुमनसः सर्वार्थानाम् उपक्रमे जं नत्वा कृतकृत्यः स्युः तं नमामि गजाननम्। उपमञ्चं विराजमानाः अद्यतनस्य अतिथयः स्वामीपादाः मन्त्रिणः गुरवः वसिष्ठपादाः अस्माकं प्राचार्याः समन्वयकाः अस्य कार्यक्रमस्य च सम्मुखस्थाः अस्माकं गुरवः विभिन्नस्थानेभ्यः समागताः अस्माकं विद्वांसः गुरवः सहकर्मिणः बान्धवः अन्ये मीडियाजनाः कर्मचारिणः बान्धवः छात्राश्च महतः सौभाग्यस्य अयं विषयः मन्ये एतावत्पर्यन्तं यद्यपि मया 55 वर्षाणि व्यतीतानि एतद्दृशः कार्यक्रमाः मया नवलोकिताः। इदानीं यः कार्यक्रमः अस्माभिः अवलोक्यते शास्त्रार्थप्रशिक्षणवर्गः इति। वयं तु भारतीयाः, अस्माकं देशः इदं भारतवर्षम्। यह देशः मुख्यतया मुनिऋषिभिः परिकल्पितः स्तुष्टः इति अस्माभिः वक्तुं शक्यते। मुनिऋषीणाम् अयं देशः, यस्मिन् देशे समाज शृङ्खलितः भवतु, जनाः सुशिक्षिताः भवन्तु, जनाः न्यायेन सह तिष्ठन्तु, सुखिनः भवन्तु इति धिया मुनिभिः ऋषिभिः नैके नियमाः प्रणीताः। ये नियमाः आदौ वेदेषु अस्माभिः उपलब्धाः। क्रमशः शास्त्राणि वेदेभ्यः समागतानि। तानि शास्त्राणि ज्ञातुम् अस्माकं कृते कश्चन माध्यमः अपेक्ष्यते। तदेव माध्यमं भवति प्रशिक्षणं। शास्त्रम् इत्युक्ते ससु अनुशासनेश्व इत्यस्मात् धातोः ट्रन् प्रत्यये शास्त्रम् इति अस्माभिः उच्यते। शासति इति शास्त्रं वा इति वक्तुं शक्यते। येन अस्माभिः अस्माकं शासनम् इष्यते, येन राजानः शासनं कुर्वन्ति, वयं शासिताः भवामः। शास्त्रं विना कश्चित् समाजः स्थातुं क्षणमपि न तिष्ठति, तत्र मत्स्यन्यायः आगन्तुं शक्नुयात्। अतएव इदं यत् भारतवर्षम् अयं यः देशः सः देशः पृथिव्याः गुरुः इति उच्यते अस्माभिः। अस्माकं ये गुरवः ते पृथिव्यां ये जनाः तान् सर्वान् उपदिशन्ति इति अस्माभिः उपदिश्यन्ते। अतएव मनुस्मृतौ मनुना उक्तम् अस्ति एतद्देश प्रसुप्तस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः। पृथिव्यां ये खलु मानवाः विद्यन्ते ते अस्मादेव भारतवर्षात् शिक्षां लब्धवन्तः।
तर्हि अस्माकम् अयमेव देशः यस्मिन् देशे मुनयः ऋषयः शासनव्यवस्थां कृतवन्तः। तां शासनव्यवस्थां यदि अस्माभिः इष्यते तर्हि अस्माभिः शास्त्राणि अवलोकनीयानि। शास्त्रपठनाय शास्त्रज्ञानाय यदि प्रशिक्षणं न प्राप्यते तर्हि शास्त्रे यत् अर्थः निहितः अस्ति, यत् तत्त्वं निहितम् अस्ति तदेव ज्ञातुं न शक्यते अस्माभिः। तत्त्वज्ञानं विना शास्त्रपठनं निरर्थकं भवति। अतएव तदर्थं कश्चन माध्यमः आवश्यकः। यदा कश्चित् छात्रः कलमेन लिखति इत्युक्ते कलमं विना लेखनकर्म न भवति, तथैव प्रशिक्षणं विना एतत् कार्यं सम्भवपरं नैव भवति। अतएव छात्राणाम् अवबोधनाय, छात्राणां सुलभज्ञानाय, शास्त्रसंरक्षणाय इयं या व्यवस्था अस्माभिः परिकल्पिता सा व्यवस्था मन्ये यद्यपि प्राचीना केषुचित् स्थानेषु भारतवर्षस्य दाक्षिणात्ये एवं उत्तरे वाराणस्यां कानिचित् स्थानानि विहाय अस्माभिः बाहुल्येन नैव अवलोक्यन्ते एतादृशाः कार्यक्रमाः। अस्माकं ये इदानीन्तन प्राचार्याः झामोदयाः विद्यन्ते तेषां कल्पना प्रसुप्तः अयं कार्यक्रमः। अस्माभिः तु एतद् अवलोक्यते किं भूतः अयं कार्यक्रमः। अस्य दर्शनार्थम् अस्माकं यः अभिलाषः अस्ति स एव अभिलाषः इदानीम् अनेन कार्यक्रमेण पूर्यते इति अस्माभिः वक्तुं शक्यते। अतएव एतस्य ज्ञानाय अयं कार्यक्रमः एतैः कल्पितः। इयं या परंपरा अस्माकं भारतीय परंपरा, इयं या संस्कृति अस्माकं भारतीय संस्कृतिः, तस्याः संस्कृतेः संरक्षणाय, तस्याः परंपरायाः संरक्षणाय इयं परिकल्पना अस्ति। अत्र जे बहितः समागताः, अत्र जे विद्यमानाः विद्यन्ते अस्माकं छात्राः, शिक्षकाः, आचार्याः, प्राचार्याः, तेषां समेषां सहयोगः अत्र विद्यते। अस्माभिः अस्माकं परंपरायाः रक्षा कर्तव्या, इदमेव अस्माकं परमं कर्तव्यम् अस्ति। अस्माभिः यदि कर्तव्यस्य रक्षा न क्रियते तर्हि धर्महानिः भवति। आचारः परमो धर्मः इति धर्मशास्त्रे अस्माभिः प्राप्यते। आचारः इत्युक्ते आचरणं यदेव अस्माभिः प्रतिदिनम् आचर्यते, प्रतिपदक्षेपम् आचर्यते, तत् यदि कर्मत्वेन वा अस्माभिः अभिधीयते तदेव यदि तस्य रक्षा अस्माभिः न क्रियते तर्हि धर्मस्य ग्लानिः भवति। यदा धर्मस्य ग्लानिः कुत्रचित् भवति स्वयं भगवान् अवतरति धर्मरक्षार्थम्। अतएव उक्तम् अस्ति भवद्भिः ज्ञायते यदा यदा हि धर्मस्य ग्लानिर्भवति भारत। हे भारतवासिनः, भ्रातरः, भगिन्यश्च, वयं कृतसंकल्पः भवेम यद् अस्माकं या परंपरा, या संस्कृतिः, तस्याः संरक्षणम् अस्माकम् एव कर्तव्यं ध्येयं स्यात्। तदर्थम् इदं यत् कर्म अस्माभिः क्रियते, इदं यत् अनुष्ठानं तस्य संरक्षणार्थं वयं कटिबद्धाः। यदेव अस्य सम्पादनं सुचारुतया भवतु इति अस्माभिः लक्ष्यते। एवं धर्मः संरक्षणीयः, धर्मस्य रक्षा अस्माभिः कर्तव्या इत्युक्ते धर्मशास्त्रस्य छात्रत्वेन वक्तुं शक्यते आचारः परमो धर्मः। तर्हि आचारः अस्माकं परमध्येयः भवति। समेषां कृते तत् कर्म क्रियते। प्रातः आरभ्य सायं यावत् शयनं यावत् अस्माभिः बहुविधानि कार्याणि क्रियन्ते। तद् यदि आचारसन्निधं न भवति तर्हि तदेव कुकर्म इति अस्माभिः वक्तुं शक्यते। किं तर्हि कर्म, किं अकर्म, किं करणीयं, किं न करणीयम्, एतस्य ज्ञानाय शास्त्राणि भवन्ति प्रमाणभूतानि। अतएव शास्त्रार्थ ज्ञानं यदि न भवति शास्त्रपठनेन लाभः नास्ति। यतः मीमांसायाम् उक्तमस्ति अथातो धर्म जिज्ञासा। धर्मज्ञानाय पठनं पाठनम् आवश्यकं। पठन पाठनं विना अर्थज्ञानं न भवति, अर्थज्ञानं विना धर्मज्ञानः न भवति। अतएव यः धर्मः, यः आचारः, यत् कर्म, तस्य सर्वस्य संरक्षणाय अस्माभिः कश्चन प्रयासः क्रियते। तस्मिन् प्रयासे भवन्तः सर्वे समागताः सन्ति, सर्वे अत्र भागग्रहीतारः सन्ति। अतः
अयं कार्यक्रमः यथा सफलः भवेत् तदर्थं समेषां पक्षतः अस्माभिः समेषां यत् कर्तव्यं तदेव इच्छन् इदानीम् एतस्मिन् अवसरे वाण्याः विरामः दीयते। भवत् जयतु संस्कृतं जयतु भारतम्। कार्यक्रमस्यास्य वस्तुतः उद्देश्यं किम् एवमेव तस्य स्वरूपं कथं भविष्यति इत्यादिकम् अत्यन्त सुचारुरूपेण अस्माकं कृते परिचयं कारितवन्तः परिसरस्य धर्मशास्त्रविभागाध्यक्षाः आचार्याः ललितकुमारसाहु महाभागाः। अतः तेभ्यः धन्यवादाः भूयो भूयः निवेद्यन्ते। इदानीं समारोहेऽस्मिन् वाराणसी सम्पूर्णानंद संस्कृत विश्वविद्यालयतः तस्य न्यायशास्त्र विभागाध्यक्षचराः आचार्याः वशिष्ठ त्रिपाठी महाभागाः अत्र समुपस्थिताः सन्ति। एतादृशाः महाभागाः अतिथयश्च अस्मिन् कार्यक्रमे समुपस्थिताः इति एतत्तु अस्माकं सौभाग्यविशेषो वर्तते। तदर्थम् अहं प्रार्थये आचार्यान् वशिष्ठ त्रिपाठी महाभागान् यत् स्वकीय आशीर्वचोभिः अस्मान् अनुगृह्णन्तु इति।